वयस्याः ई पाठशालायाम् अत्र भवतां सर्वेषामपि हार्दं स्वागतम्। अहमस्मि राजारामशुक्लः, वाराणसीस्थ काशी हिन्दू विश्वविद्यालये वैदिकदर्शनविभागे आचार्यः अस्मि। अद्य वयं न्यायशास्त्रस्य मूर्धस्थानापन्नं ग्रन्थं न्यायसिद्धान्तमुक्तावली इत्याख्यम् आश्रित्य तत्र च विशेषरूपेण प्रत्यक्षप्रक्रियां, तत्रापि विशेषरूपेण इन्द्रियस्वरूपम्, इन्द्रियैः अर्थानां यः सन्निकर्षः, येन सन्निकर्षेण प्रत्यक्षज्ञानं जन्यते, तस्य सन्निकर्षस्य विषये विशिष्य चर्चां करिष्यामः। भवद्भिः पूर्वं सत्रेषु अवलोकितमेव यत् इन्द्रियेण अर्थस्य यः सन्निकर्षः, तेन सन्निकर्षेण प्रत्यक्षज्ञानं जन्यते, अतः सः सन्निकर्षः व्यापारः भवति। व्यापारः करणजन्यः करणजन्यकार्यजनकश्च भवति इत्यपि अस्माभिः अवलोकितम्। प्रत्यक्षस्थले प्रत्यक्षज्ञानं कार्यं, तादृशकार्यं प्रति इन्द्रियं करणं भवति। इन्द्रियं तु साक्षात् विषयेन सम्बद्धं न भवति इति कृत्वा विषयेन्द्रियसन्निकर्षः अपेक्षितो भवति। तदर्थं सः व्यापाररूपः कश्चन सन्निकर्षः शास्त्रेषु स्वीकृतः। स च सन्निकर्षः विषयभेदेन तत्र भिद्यते। तं सन्निकर्षमधिकृत्य इन्द्रियस्य स्वरूपञ्च अधिकृत्य अद्य वयं चर्चां करिष्यामः। यथा पूर्वमेव उक्तम्, इन्द्रियाणि षड्विधानि भवन्ति। षड्विधैः इन्द्रियैः जन्यं ज्ञानमपि षड्विधं भवति इत्यपि अस्माभिः दृष्टम्। तत्र षड्विधेऽपि प्रत्यक्षे इन्द्रियं कारणं भवति। व्यापारजनकं सत् असाधारणं कारणं करणं भवति। एतच्च प्रत्यक्षनिरूपणावसरे पूर्वमेव प्रतिपादितम्। इन्द्रियद्वारा प्रत्यक्षज्ञाने जननीये तु इन्द्रियार्थसन्निकर्षः व्यापारः, तथा च इन्द्रियस्य सन्निकर्षरूपव्यापारजनकत्वात् प्रत्यक्षज्ञानं प्रति असाधारणकारणत्वाच्च इन्द्रियं प्रत्यक्षज्ञानं प्रति करणं भवति। अत्र तावदिदं ज्ञातव्यं यत् कारणं द्विविधं भवति, असाधारणकारणं साधारणकारणञ्च। कार्यसामान्यं प्रति यत् कारणं भवति तत् साधारणकारणं भवति, यथा कालः इत्यादिः। जगति यत्र कुत्रापि यत् किमपि उत्पद्यते तत्र सर्वत्र कालस्य कारणता भवति। यतो हि कार्यजातं कस्मिंश्चित् काले एव उत्पद्यते। साधारणकारणानि तु परिगणितानि सन्ति। ईश्वरः, ईश्वरज्ञानम्, ईश्वरयत्नः, ईश्वरेच्छा, कालः, दिक्, अदृष्टम् अर्थात् धर्माधर्मो, प्रागभावः, प्रतिबन्धकाभावश्च इत्येतानि साधारणकारणानि परिगणितानि सन्ति। यच्च कारणं कार्यविशेषम् एव जनयति न तु कार्यसामान्यं, तत् असाधारणं कारणं भवति। यथा घटं प्रति दण्डः, दण्डेन घटः उत्पद्यते, न तु जगति विद्यमानं सर्वं कार्यम्। अतः दण्डः घटस्य असाधारणं कारणं भवति। तथैव इन्द्रियम् अपि प्रत्यक्षज्ञानं प्रति असाधारणं कारणं भवति। प्रत्यक्षज्ञानस्य करणमेव प्रत्यक्षप्रमाणं कथ्यते। अतः इन्द्रियस्य प्रत्यक्षज्ञानं प्रति करणत्वात् इन्द्रियमेव प्रत्यक्षप्रमाणं भवति। तत्र तावत् जिज्ञासा जायते, किन्नाम इन्द्रियत्वं? न हि तज्जातिः भवितुमर्हति पृथ्वीत्वादिना साङ्कर्यात्। साङ्कर्यं तु जातिबाधकेषु अन्यतमम्। उक्तं हि व्यक्तेरभेदः तुल्यत्वं
संकरोत्थानवस्थितिः रूपहानिः असंबन्धः जातिबाधकसंग्रहः इति। अत्र प्रसंगात् सांकर्यस्य चर्चा क्रियते। पूर्वं यथा उक्तं परस्परात्यन्ताभावसमानाधिकरणधर्मयोः एकत्र समावेशः संकरत्वं, यथा भूतत्वमूर्तत्वयोः। भूतत्वाभावस्य अधिकरणे मनसि मूर्तत्वं वर्तते, मूर्तत्वाभावस्य अधिकरणे आकाशे भूतत्वं वर्तते। उभयोः समावेशः पृथिव्यादिषु वर्तते। भूतत्वं नाम बहिरेन्द्रियग्राह्यविशेषगुणवत्वं। विशेषगुणाः रूपरसगन्धस्पर्श सांसिद्धिकद्रवत्वस्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्माधर्म भावनाः पूर्वमुक्ताः। तेषु रूप रस गंध स्पर्श सांसिद्धिकद्रवत्व स्नेह शब्दाः बहिरेन्द्रियग्राह्याः। तदाश्रयद्रव्याणि पृथ्वी जलं तेजः वायुः आकाशश्च। अतः इमानि द्रव्याणि भूतद्रव्याणि इति कथ्यन्ते। मूर्तत्वं क्रियावत्वम् अपकृष्टपरिमाणवत्वं वा। द्रव्येषु आकाशः कालः दिक् आत्मा च इति विभुद्रव्याणि। विभुषु महत्परिमाणं भवति, न तु अपकृष्टपरिमाणम्। एवमेव तत्र क्रियापि न भवति। अतः तदतिरिक्तानि पृथ्वी जलं तेजः वायुः मनः एतानि मूर्तद्रव्याणि भवन्ति। अनेन रेखाचित्रेण अस्माभिः भूतत्वमूर्तत्वयोः सांकर्यं द्रष्टुं शक्यते। भूतत्वं विहाय मूर्तत्वं मनसि तिष्ठति, एवं मूर्तत्वं विहाय भूतत्वम् आकाशे तिष्ठति। उभयोः समावेशः पृथिव्यादिचतुष्टये वर्तते इति द्वयोः सांकर्यात् तयोः जातित्वं न स्वीक्रियते। तथैव पृथ्वीत्वाभावाधिकरणे रसनेन्द्रिये इन्द्रियत्वं वर्तते। इन्द्रियत्वाभावाधिकरणे घटे पृथ्वीत्वं वर्तते। पृथ्वीत्व इन्द्रियत्वयोः एकत्र समावेशः घ्राणेन्द्रिये वर्तते। अतः पृथ्वीत्वेन सांकर्यात् इन्द्रियत्वं न जातिः। एतदपि अधोलिखितेन रेखाचित्रेण अस्माभिः ज्ञातुं शक्यते। इन्द्रियत्वं विहाय पृथ्वीत्वं घटे वर्तते। पृथ्वीत्वं विहाय इन्द्रियत्वं रसनेन्द्रिये वर्तते। उभयोः समावेशः घ्राणेन्द्रिये वर्तते। यथा पृथ्वीत्वेन सांकर्यं भवति, तथैव जलत्वतेजस्त्वा वायुत्वायैः अपि सांकर्यम् उक्तरीत्यैव सम्भवति इति कृत्वा इन्द्रियत्वं न जातिः। तर्हि किन्नाम इन्द्रियत्वं? तत्र इन्द्रियलक्षणमुच्यते। शब्देतरोद्भूत विशेषगुणानाश्रयत्वे सति ज्ञानकारणमनस्संयोगाश्रयत्वम् इन्द्रियत्वमिति। अत्र इदमवधेयं श्रोत्रेन्द्रिये उद्भूतविशेषगुणः शब्दः तिष्ठति। श्रोत्रेन्द्रियस्य आकाशरूपत्वात्। घ्राणरसनचक्षुः त्वक्षु रूपरसगन्धस्पर्शादयः अनुद्भूतविशेषगुणाः तिष्ठन्ति, न तु उद्भूताः। मनसि च कोऽपि विशेषगुणः न तिष्ठति। तथा च शब्देतरोद्भूतविशेषगुणाः घटादौ वर्तमानाः रूपरसादयः तदनाश्रयत्वं सर्वेषु इन्द्रियेषु वर्तते। एवं ज्ञानकरणमनस्संयोगः इन्द्रियमनस्संयोगः तदाश्रयत्वमपि सर्वेन्द्रियेषु वर्तते इति लक्षणसमन्वयः। विशेषणदलानुपादाने ज्ञानकारणमनस्संयोगाश्रयत्वस्य आत्मनि सत्वात् अतिव्याप्तिः। आत्मनस्संयोगोऽपि ज्ञानकारणम् इति पूर्वमेव उक्तम्। विशेष्यदलानुपादाने च आत्मनि शब्देतरोद्भूतविशेषगुणस्य ज्ञानादेर्वर्तमानत्वात् नातिव्याप्तिः। विशेषणदलानुपादाने च
आत्मनि शब्देतरोद्भूतविशेषगुणस्य ज्ञानादेः वर्तमानत्वात् नातिव्याप्तिः। एवम् उक्तलक्षणे विशेष्यदलानुपादाने शब्देतरोद्भूतविशेषगुणानाश्रयत्वस्य कालादावपि सत्त्वात् तत्र कस्यापि विशेषगुणस्य अभावात् अतिव्याप्तिः। तदुपादाने च कालादौ ज्ञानकारणमनस्संयोगाश्रयत्वाभावात् नातिव्याप्तिः। शब्देतरेति पदानुपादाने च श्रोत्रेन्द्रिये शब्दात्मक उद्भूतविशेषगुणानाश्रयत्वाभावात् अव्याप्तिः। तदुपादाने च शब्देतरोद्भूतविशेषगुणो न शब्दः अपितु रूपादिः तदनाश्रयत्वस्य श्रोत्रे सत्त्वात् नाव्याप्तिः। उद्भूतपदानुपादाने च शब्देतरविशेषगुणः अनुद्भूतरूपादिः तदाश्रयत्वमेव चक्षुरादौ वर्तते इति तत्र अव्याप्तिः स्यात्। उद्भूतपदोपादाने च चक्षुरादौ उद्भूतरूपादीनाम् अभावान्नाव्याप्तिः। विशेषपदानुपादाने च शब्देतरोद्भूतगुणः संयोगादिः तदाश्रयत्वस्यैव सर्वेन्द्रियेषु विद्यमानत्वात् असम्भवः स्यात्। तदुपादाने च संयोगादौ विशेषगुणत्वाभावात् तेषां ग्रहणासम्भवान् न असम्भवः। विशेष्यदले ज्ञानकारणपदानुपादाने कालादीनां विभुतया तत्र मनस्संयोगाश्रयत्वस्य सत्त्वात् विशेषणदलस्य च सत्त्वात् अतिव्याप्तिः स्यात्। तदुपादाने च कालमनस्संयोगे ज्ञानकारणत्वाभावान् नातिव्याप्तिः इति दलकृत्यम् अस्माभिः इन्द्रियलक्षणस्य ज्ञातव्यम्। इन्द्रियस्वरूप प्रत्यक्षप्रमाणेन प्रत्यक्षप्रमात्मकज्ञाने जननीये सन्निकर्षस्य आवश्यकता भवति। इन्द्रियस्य विषयेण साकं सन्निकर्षं विना विषयस्य प्रत्यक्षं न भवति। अतः प्रत्यक्षज्ञानं प्रति इन्द्रियार्थसन्निकर्षः कारणत्वेन स्वीकृतः अस्ति। स च सन्निकर्षः लौकिकालौकिकभेदेन द्विविधो भवति। लौकिकस्तावत् सन्निकर्षः षड्विधः, अलौकिकस्तु सामान्यलक्षणज्ञानलक्षणयोगजभेदेन त्रिविधो भवति। अत्र षड्विधलौकिकसन्निकर्षाः निरूप्यन्ते। तथा हि प्रत्यक्षात्मकं कार्यं विषयतासम्बन्धेन यत्र तिष्ठति तत्र इन्द्रियस्य यो हि सम्बन्धः स एव इन्द्रियार्थसन्निकर्षः इति कथ्यते। स च सन्निकर्षः संयोग संयुक्तसमवाय संयुक्तसमवेतसमवाय समवाय समवेतसमवाय विशेषणविशेष्यभावभेदेन षड्विधः। इदानीं सन्निकर्षाणां प्रत्येकशः निरूपणं क्रियते। प्रथमः सन्निकर्षः संयोगसन्निकर्षः। इन्द्रियद्वारा द्रव्यप्रत्यक्षे संयोगसन्निकर्षः कारणं भवति। द्रव्यग्राहकाणि इन्द्रियाणि त्रीणि चक्षुः त्वक् मनश्च, तथा च द्रव्यचाक्षुषं प्रति द्रव्यत्वाचं प्रति द्रव्यमानसं प्रति च संयोगसन्निकर्षः कारणं भवति। यथा चक्षुरिन्द्रियेण अयं घटः इत्याकारकं चाक्षुषप्रत्यक्षं जायते तच्च प्रत्यक्षं विषयतासम्बन्धेन घटे तिष्ठति। ज्ञानं विषयतासम्बन्धेन स्वविषये तिष्ठति इति ज्ञायते एव। तत्रैव घटे संयोगसम्बन्धेन चक्षुः वर्तते। अतः चक्षुषा द्रव्यप्रत्यक्षं प्रति संयोगसन्निकर्षः कारणं भवति। एवमेव अन्यानि उदाहरणानि अपि अधोलिखितैः चित्रमाध्यमैः अस्माभिः ज्ञातुं शक्यन्ते। द्वितीयसम्बन्धः संयुक्तसमवायः। द्रव्ये समवायसम्बन्धेन ये पदार्थाः तिष्ठन्ति तेषां द्रव्यसमवेतानां चाक्षुषं त्वाचं मानसं घ्राणजं रासनं च प्रत्यक्षं प्रति इन्द्रियसंयुक्तसमवायः सन्निकर्षः भवति।
यथा चक्षुषा घटरूपप्रत्यक्षं जायते तच्च प्रत्यक्षं विषयतासम्बन्धेन घटरूपे तिष्ठति तत्र चक्षुषः संयोगो भवितुं न शक्नोति रूपस्य गुणत्वात् गुणे गुणानङ्गीकारात्। अतः चक्षुः संयुक्त समवाय संबंधेन रूपे तिष्ठति। अतः चक्षुरिन्द्रियं स्वसंयुक्त समवाय संबंधेन रूपे तिष्ठति। चक्षुस्संयुक्तो घटः तस्य समवायो रूपे वर्तते तथा च द्रव्य समवेत रूपादि चाक्षुषं प्रति संयुक्त समवायसन्निकर्षः कारणं भवति। अन्यानि अपि उदाहरणानि अधोलिखित चित्रमाध्यमैः ज्ञातुं शक्यन्ते। तृतीयसन्निकर्षः संयुक्त समवेत समवायः। द्रव्ये समवाय संबंधेन ये पदार्थाः तिष्ठन्ति तत्र समवाय संबंधेन वर्तमानानाम् अर्थात् द्रव्य समवेत समवेतानां पदार्थानां चाक्षुष त्वाच मानस घ्राणज रासन प्रत्यक्षं प्रति संयुक्त समवेत समवाय सन्निकर्षः कारणं भवति। यथा चक्षुषा रूपत्व विषयकं प्रत्यक्षं जायते तच्च प्रत्यक्षं विषयता संबंधेन रूपत्वे तिष्ठति तत्र चक्षुरिन्द्रियं स्वसंयुक्त समवेत समवाय संबंधेन वर्तते। तथा ही चक्षुस्संयुक्तो घटः तत्संवेतं रूपं तस्य समवायः रूपत्वे वर्तते। तथा च द्रव्य समवेत समवेत चाक्षुषं प्रति स्वसंयुक्त समवेत समवाय सन्निकर्षः कारणं भवति। एवमेव अन्यानि उदाहरणानि चित्रमाध्यमेन अवगन्तव्यानि। चतुर्थः सम्बन्धः समवायः। श्रोत्रेन्द्रियेण शब्दसाक्षात्कारे समवायसन्निकर्षः कारणं भवति। यथा श्रोत्रेण शब्दप्रत्यक्षं जायते तच्च प्रत्यक्षं विषयतासम्बन्धेन शब्दे तिष्ठति तत्र श्रोत्रेन्द्रियस्य समवायोऽपि वर्तते। कर्णविवरवर्त्याकाशमेव श्रोत्रं भवति। आकाशे शब्दः समवायेन तिष्ठति अतः श्रोत्रशब्दयोः समवायो भवति। तस्मात् शब्दश्रावणप्रत्यक्षं प्रति समवायसन्निकर्षः कारणं भवति। एतच्च रेखाचित्रमाध्यमेन अवगन्तव्यम्। अत्र हि कार्यं शब्दश्रावणप्रत्यक्षं तच्च विषयतासम्बन्धेन शब्दे तिष्ठति तत्रैव श्रोत्रं स्वसमवायसम्बन्धेन तिष्ठति। श्रोत्रं हि आकाशं तत्समवायः शब्दे अस्ति इति कृत्वा स्वसमवायसम्बन्धेन श्रोत्रेन्द्रियं शब्दे तिष्ठति इति कार्यकारणयोः सामानाधिकरण्यम् अवगन्तव्यम्। पंचमः सम्बन्धः समवेतसमवायः। शब्दे समवायसम्बन्धेन वर्तमानस्य शब्दत्वस्य साक्षात्कारे समवेतसमवायसन्निकर्षः कारणं भवति। यथा श्रोत्रेन्द्रियेण शब्दत्वप्रत्यक्षं जायते तच्च प्रत्यक्षं विषयतासम्बन्धेन शब्दत्वे तिष्ठति तत्रैव श्रोत्रमपि समवेतसमवायसम्बन्धेन तिष्ठति। श्रोत्रसमवेतः शब्दः तस्य समवायः शब्दत्वे वर्तते तथा च श्रोत्रेन्द्रियेण शब्दत्वसाक्षात्कारे समवेतसमवायसन्निकर्षः कारणम्। इदमपि चित्रमाध्यमेन अवगन्तुं शक्यते। षष्ठः सम्बन्धः विशेषणविशेष्यभावः। अयं सन्निकर्षो विशेषणतासन्निकर्षः इति कथ्यते। अभावप्रत्यक्षे विशेषणतासन्निकर्षः कारणम्। यथा चक्षुषा घटाभाववद्भूतलम् इत्याकारकं घटाभावप्रत्यक्षं ज्ञायते तच्च प्रत्यक्षं विषयतासम्बन्धेन घटाभावे तिष्ठति तत्रैव घटाभावे चक्षुः स्वसंयुक्तविशेषणतासम्बन्धेन तिष्ठति। चक्षुस्संयुक्तं भूतलं तन्निरूपितविशेषणता घटाभावे वर्तते। घटाभाववद्भूतलमिति ज्ञाने
भूतलं विशेष्यं घटाभावः विशेषणं वर्तते। एवमेव अन्यानि अपि उदाहरणानि चित्रमाध्यमेन अवगन्तुं शक्यन्ते। यद्यपि विशेषणता नानाविधा तथापि सर्वासां विशेषणतानां विशेषणतात्वेन ऐक्यम् इति दृष्ट्या ग्रन्थकारैः विशेषणताख्यः एकः एव सन्निकर्षः उक्तः। स च विशेषणताख्यः सन्निकर्षः भूतले घटाभावप्रत्यक्षे, घटे पटत्वाभावप्रत्यक्षे, पटत्वे घटत्वाभावप्रत्यक्षे एवं रीत्या सर्वेषाम् अभावानां प्रत्यक्षे कारणं भवति साक्षात् परम्परया। स्वसंयुक्तविशेषणता, स्वसंयुक्तसमवेतविशेषणता, स्वसंयुक्तसमवेतसमवेतविशेषणता, स्वसमवेतविशेषणता एवं रीत्या अनेकाः विशेषणताः सन्निकर्षत्वेन स्वीकर्तुं शक्यन्ते। एतच्च सर्वमपि अधोलिखितैः रेखाचित्रैः सहजतया अवगन्तुं शक्यते। अत्र द्रव्यप्रत्यक्षे संयोगसन्निकर्षः कारणम् इत्येवं कार्यकारणभावः यदि स्वीक्रियते तदा एषा आशंका उद्भवति यत् त्वगिन्द्रियसन्निकर्षे जाते घटस्य चाक्षुषप्रत्यक्षापत्तिः प्रत्यक्षकारणीभूतस्य सन्निकर्षस्य विद्यमानत्वात्। अतः द्रव्यचाक्षुषप्रत्यक्षे विशिष्य चक्षुस्संयोगः कारणं, द्रव्यत्वाचप्रत्यक्षे त्वक्संयोगः कारणम् इत्येवं रूपेण विशेषरूपेणैव कार्यकारणभावः स्वीकर्तव्यः। इदानीम् एका शङ्का उद्भवति। यथा घटनीले वर्तमानस्य नीलत्वस्य प्रत्यक्षं भवति तथैव पृथ्वीपरमाणुनीले वर्तमानस्य नीलत्वस्यापि प्रत्यक्षं कथं न भवति। कस्यापि वस्तुनः प्रत्यक्षं तदा एव भवति यदा प्रत्यक्षकारणीभूतानां यावताम् उपस्थितिर्जायते। प्रत्यक्षकारणीभूतेषु कस्यचन एकस्यापि अनुपस्थितौ कार्यस्य उत्पत्तिर्न भवति। अतः पृथ्वीपरमाणुनीलगतनीलत्वस्य प्रत्यक्षं तदैव सम्भवति यदा नीलत्वप्रत्यक्षकारणीभूतानां सर्वेषाम् उपस्थितिर्भवेत्। तत् अस्ति न वा इति विचारयामः। प्रत्यक्षे उद्भूतरूपस्य आलोकसंयोगस्य इन्द्रियार्थसन्निकर्षस्य महत्त्वस्य च कारणता भवति। यथा घटनीलगतनीलत्वस्य प्रत्यक्षं भवति तत्र किमस्ति इति प्रथमं पश्यामः। घटनीलत्वे स्वाश्रयसमवेतसमवायसम्बन्धेन उद्भूतरूपम् आलोकसंयोगः महत्त्वञ्च वर्तते। तथा हि स्वम् उद्भूतरूपादि स्वाश्रयः घटः तत्समवेतः घटनीलः तत्समवायः नीलत्वे अस्ति। तथैव घटनीलत्वे चक्षुस्संयुक्तसमवेतसमवायसम्बन्धोऽपि वर्तते। चक्षुस्संयुक्तो घटः तत्समवेतः घटनीलः तत्समवायः नीलत्वे इति। परमाणुनीलत्वेपि चक्षुस्संयुक्तसमवेतसमवायसन्निकर्षो विद्यते। चक्षुस्संयुक्तः परमाणुः तत्समवेतः परमाणुनीलः तत्समवायः नीलत्वे वर्तते एव। स्वाश्रयसमवेतसमवायसम्बन्धेन आलोकसंयोगः उद्भूतरूपम् अपि च तत्र विद्येते। स्वम् आलोकसंयोगः उद्भूतरूपञ्च स्वाश्रयः परमाणुः तत्संवेतः परमाणुनीलः तत्समवायः नीलत्वे वर्तते एव। ननु परमाणु कथम् उद्भूतरूपं भवेत्? तथा सति परमाणोः प्रत्यक्षतापत्तिः स्यात् उद्भूतरूपस्य प्रत्यक्षं प्रति कारणत्वात् इति तु न शङ्क्यम्। परमाणु उद्भूतरूपसत्त्वेपि महत्त्वाभावात् तस्य प्रत्यक्षं न सम्भवति। अतः परमाणु उद्भूतरूपसत्त्वे किमपि बाधकं नास्ति। यदि तु परमाणु उद्भूतरूपं न स्वीक्रियते तदापि परमाणुनीलत्वे
उद्भूतरूपसम्बन्धस्तु भवत्येव। तथा हि घटनीले नीलत्वं वर्तते, तत्र स्वाश्रयसमवेतसमवायसम्बन्धेन उद्भूतरूपं वर्तते। घटनीले विद्यमानं नीलत्वं परमाणुनीले विद्यमानं नीलत्वञ्च एकमेव, यतो हि नीलत्वजातिः सर्वस्मिन्नपि नीले एकैव। अतः घटनीलत्वे उद्भूतसम्बन्धः अस्ति। अतः घटनीलत्वे उद्भूतरूपसम्बन्धः अस्ति चेत् परमाणुनीलत्वे अपि उद्भूतरूपसम्बन्धः अस्त्येव। अनेनैव प्रकारेण महत्त्वसम्बन्धोऽपि अवगन्तव्यः। परमाणु महत्त्वाभावात् परमाणुमादाय महत्त्वं परमाणुनीलत्वे न गच्छति, किन्तु घटनीलत्वे स्वाश्रयसमवायसम्बन्धेन महत्त्वं वर्तते। किन्तु घटनीलत्वे स्वाश्रयसमवेतसमवायसम्बन्धेन महत्त्वं वर्तते। घटनीले नीलत्वं परमाणुनीले नीलत्वञ्च एकमेव इति परमाणुनीलेपि महत्त्वसम्बन्धः परमाणुनीलत्वेपि महत्त्वसम्बन्धः वर्तते एव। एवं रीत्या प्रत्यक्षकारणीभूतानां सर्वेषां पदार्थानां वर्तमानतया परमाणुनीले नीलत्वस्य प्रत्यक्षं कुतो न जायते इति प्रश्नः। एवमेव पृथ्वीपरमाणु पृथ्वीत्वस्य अपि प्रत्यक्षत्वापत्तिः सम्भवति। तत्रापि पृथ्वीत्वे चक्षुस्संयुक्तसमवायसन्निकर्षः स्वाश्रयसमवायसम्बन्धेन आलोकसंयोगः उद्भूतरूपञ्च वर्तते। एवमेव घटे वर्तमानस्य पृथ्वीत्वस्य परमाणु वर्तमानस्य च पृथ्वीत्वस्य अभिन्नतया उक्तरीत्यैव महत्त्वसम्बन्धोऽपि वर्तते एव। एवं प्रश्ने उदिते अत्र उच्यते द्रव्यसमवेतानां प्रत्यक्षे पृथग्रूपेण सन्निकर्षस्य उद्भूतरूपस्य महत्त्वस्य च कारणता न स्वीक्रियते, किन्तु द्रव्यसमवेतचाक्षुषप्रत्यक्षे उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवायसन्निकर्षः कारणम् इति कार्यकारणभावः स्वीकर्तव्यः। अर्थात् यत्र चक्षुस्संयोगः वर्तते तत्रैव उद्भूतरूपम् अपि वर्तते। अतः यत्र चक्षुस्संयोगः वर्तते तत्रैव उद्भूतरूपं महत्त्वञ्च भवेत्। तथा च पृथ्वीपरमाणु पृथ्वीत्वस्य चाक्षुषप्रत्यक्षं न सम्भवति। तत्र यत्र चक्षुस्संयोगः वर्तते पृथ्वीपरमाणु तत्र महत्त्वं नास्त्येव। घटे तु पृथ्वीत्वस्य चाक्षुषं प्रत्यक्षं सम्भवति। तत्र चक्षुस्संयुक्तः यः घटः तत्र उद्भूतरूपं महत्त्वञ्च उभयमपि वर्तते। अर्थात् उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तः घटः तत्समवायः पृथ्वीत्वे वर्तते इति घटे पृथ्वीत्वस्य प्रत्यक्षं जायते। एवमेव द्रव्यसमवेतचाक्षुषप्रत्यक्षे उद्भूतरूपावच्छिन्न महत्त्वावच्छिन्न चक्षुस्संयुक्तसमवेतसमवायसन्निकर्षः कारणमिति कार्यकारणभावः वक्तव्यः। तस्मात् परमाणुनीले नीलत्वस्य चाक्षुषं प्रत्यक्षं न सम्भवति चक्षुस्संयुक्ते परमाणु महत्त्वाभावात्। इत्थम् अस्माभिः दृष्टम् इन्द्रियेण द्रव्यप्रत्यक्षे गुणप्रत्यक्षे जातिप्रत्यक्षे एवं अन्येषां पदार्थानां प्रत्यक्षे तत्तत्सन्निकर्षाः कारणानि भवन्ति। यतो हि सन्निकर्षं विना विषयाणां ग्रहणं कर्तुं न शक्नोति। इन्द्रियं तावत् दूरे तिष्ठति, विषयः देशान्तरे भवति, तयोः सन्निकर्षमन्तरा तस्य विषयस्य ग्रहणम् इन्द्रियेण कर्तुं न शक्यते। तस्मात् करणेन इन्द्रियात्मकेन प्रत्यक्षज्ञाने जननीये कश्चन व्यापारः मध्यवर्ती स्वीकर्तव्यः, स च इन्द्रियसन्निकर्षः।
ते च इन्द्रियसन्निकर्षाः विषयभेदेन नानाविधाः स्वीकृताः सन्ति। तेषु केचन सन्निकर्षाः लौकिकसन्निकर्षाः, केचन तु अलौकिकसन्निकर्षाः इति कश्चन मुख्यतः स्थूलदृष्ट्या द्विधा विभागः कृतः। लौकिकसन्निकर्षाणामपि षड्विधता उपपादिता। इन्द्रियस्य लक्षणम् उक्तं यतोहि इन्द्रियत्वस्य जातिरूपता स्वीकर्तुं न शक्यते जातिबाधकस्य सांकर्यदोषस्य सत्त्वात्। अतः अस्माभिः इन्द्रियस्य किञ्चित् विशिष्टं पारिभाषिकं स्वरूपं प्रस्तुतं। तस्य इन्द्रियस्य षड्विधसन्निकर्षाः उपपादिताः। एवं तेषां सन्निकर्षाणां माध्यमेन कथम् इन्द्रियैः तेषां विषयाणां प्रत्यक्षात्मकं ज्ञानं जन्यते इत्यपि काचन प्रक्रिया अस्माभिः उपपादिता। नमस्कारः।